ॐ श्री हनुमते नमः। ध्यानम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीहनुमते नमः। ध्यानं समर्पयामि। श्रीघटिकाचलहनुमतिस्तोत्रम्। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं। नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा। देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा। तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा। देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा। तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा। देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा। तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय। महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम्। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकम्। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमम्। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजम्। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम्। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकम्। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमम्। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजम्। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम्। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकम्। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमम्। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं। वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं। पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा। तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा। देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा। तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा। देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा। तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा। देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा। तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा। देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा। तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा। देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा। तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतं नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातःकाले द्विजोत्तमा तस्याभीष्टं ददात्याशो रामभक्तो महाबलः। श्रीघटिकाचलहनुमतिस्तोत्रं श्रीहनुमतार्पणमस्तु। ॐ श्रीहनुमते नमः।